योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य एतस्य श्रावणमासस्य च अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः भगवन्तः रसराजप्रभवः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थं सेवमानाः भवन्तः सर्वेपि सज्जनाः स्वजनाः। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन अद्य पुनरेकवारम् अस्माभिः परमपावनेऽस्मिन् श्रावणमासे शुक्लपक्षे षष्ठ्यां सौम्यवासरे एतदनुसारं जुलै मासस्य 30तमे दिनाङ्के 25-उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सुविराजमानं परमात्मानं नत्वा भवतां समेषां स्वागतं च कृत्वा पुनरेकवारं मङ्गलाचरणपुरस्सरं वयं मङ्गलं कर्तुं मङ्गलग्रन्थं प्रविशामः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः कथयन्ति किं त्याज्यं किं ग्राह्यम्। एवं च यत् त्याज्यमस्ति केन प्रकारेण तत् त्याज्यं किं ग्राह्यमस्ति तत् केन प्रकारेण ग्राह्यम्। तर्हि अत्र उक्तं स्वप्रकाशमधिष्ठानं स्वयंभूय सदात्मना ब्रह्माण्डमपि पिण्डाण्डं त्यज्यतां मलभाण्डवत्। मलभाण्डवत् पिण्डाण्डं ब्रह्माण्डम् अपि त्यज्यताम् इति अत्र कथनस्य तात्पर्यम्। तर्हि आत्मा नित्यशुद्धः बुद्धः अस्ति, नित्यः अस्ति, अव्ययः अस्ति, शाश्वतः अस्ति, सनातनः अस्ति, पुराणः अस्ति। तत्तु शास्त्रेषु बहुधा गीतं वर्तते। तर्हि आत्मनः यानि विशेषणानि सन्ति तानि एव विशेषणानि यदा विपरीतानि भवन्ति तानि पुनः सर्वाण्यपि विशेषणानि शरीरस्य भवन्ति। यथा आत्मा शुद्धः अस्ति इति बहुधा शास्त्रेषु उक्तं वर्तते। तर्हि एतस्य द्वितीयः तात्पर्यार्थः भवति यथा आत्मा शुद्धः अस्ति तद्वत् शरीरम् अशुद्धम् अस्ति। यदि आत्मा नित्यः अस्ति चेत् शरीरम् अनित्यम् अस्ति।
एवं प्रकारेण आत्मा अव्ययः अस्ति, शरीरस्य व्ययः अस्ति। तर्हि आत्मनः अस्माभिः विशेषणानि बहुधा बहुवारं श्रुतानि सन्ति, किन्तु तान्येव विशेषणानि यदा विपरीतानि भवन्ति तदानीं तानि सर्वाण्यपि विशेषणानि शरीरस्य भवन्ति। तर्हि यत्र यत्र शास्त्रेषु आत्मनः विशेषणानि प्रदत्तानि सन्ति, श्रीमद्भगवद्गीतायां परमात्मना उक्तं वर्तते यद् आत्मा अच्छेद्यः, अदाह्यः, अक्लेद्यः, अशोष्यः, नित्यः, सर्वगतः, स्थाणुः, अचलः, सनातनः, सर्वाण्यपि विशेषणानि आत्मनः। किन्तु अक्लेश्यः, अदाह्यः, तर्हि शरीरं दाह्यमस्ति, अशोष्यः, शरीरं शोषयितुं शक्नोति, तर्हि तानि सर्वाण्यपि विशेषणानि अक्लेद्यो अमदाह्योऽयम् अक्लेद्यो शोष्येव च अच्छेद्यो अमदाह्योऽय, तर्हि आत्मा अच्छेद्यः अर्थात् शरीरं छेद्यं, यथा आत्मा सर्वगतः तर्हि शरीरं न सर्वगतम्। तर्हि अस्माभिः एतावत् कालपर्यन्तं केवलम् आत्मनः विशेषणानि श्रुतानि सन्ति, तानि विशेषणानि सन्त्येव, किन्तु तेषां विशेषणानाम् अभ्यासस्तु अस्माभिः क्रियते, श्रवणं क्रियते, किन्तु आत्मा एतादृशः नित्यः शुद्धः बुद्धः अस्ति इति अस्माभिः बहुधा श्रूयते। अनुभूतिस्तु कदा भवति? यदा कश्चित् समर्थः महापुरुषः कृपां वर्षति तदानीं कदाचित् अनुभूतिः भवति। अस्माकं जन्मजन्मान्तरितं पुण्यं यदा सञ्चितं भवति तदानीं कदाचित् अनुभूतिर्भवति। कदाचित् अस्माकं दृढः अभ्यासः अस्ति, एवं च दृढः वैराग्यभावः अस्ति चेत् अस्माभिः अनुभूतिः क्रियते। किन्तु भवतु आत्मनः यानि विशेषणानि सन्ति तेषां सर्वेषामपि विशेषणानाम् अनुभवं कर्तुं न शक्यते, किन्तु तानि एव विपरीतानि कृत्वा सर्वाण्यपि विशेषणानि शरीरस्य सन्ति, तत्तु अनुभवं कर्तुं शक्यते एव। अस्माकं पुरस्ताद् वर्तते यत् स्थूलशरीरमस्ति, तर्हि तत्र तत्र किं किं भवति? अच्छेद्यः तर्हि छेद्यम्, अदाह्यः तर्हि दाह्यम्, अक्लेद्यः तर्हि क्लेद्यम्, अशोष्यः तर्हि शोष्यं, नित्यः तर्हि अनित्यः, सर्वगतः तर्हि न सर्वगतः, सनातनः तर्हि न सनातनः, असनातनः वा असनातनं शरीरं। तर्हि एवं प्रकारेण शरीरस्य सर्वाण्यपि विशेषणानि तया एव पद्धत्या ज्ञातुं शक्यते, किन्तु तस्मिन् शरीरे स्पृहा न कर्तव्या, मलभाण्डवत् तत्याज्यमस्ति इति। यावान् आत्मा शुद्धः अस्ति, ध्यानपूर्वकं सावधानेन श्रोतव्यम्, आत्मा यावान् शुद्धः अस्ति तावत् शरीरम् अशुद्धमस्ति। तर्हि अत्र भगवत्पादैः तदेकं प्रोक्तम्, अस्माभिः तज्ज्ञातं। ततः अग्रे अस्माभिः काचित् यात्रा विधीयते। चिदात्मनि सदानन्दे देहारूढमहं धियं निवेश्य लिङ्गमुत्सृज्य केवलो भव सर्वदा। एवं प्रकारेण अग्रिमः श्लोकः अस्ति। एका उपनिषद् अस्ति, तस्याः उपनिषदः नाम अस्ति अध्यात्मोपनिषत्। यदि अवसरः मिलति चेत् एतस्याः उपनिषदः अपि एकवारं स्वाध्यायः कर्तव्यः। अध्यात्मोपनिषत्, उपनिषत् शब्दः स्त्रीलिङ्गे अस्ति इति कृत्वा अस्माभिः एका उपनिषद् अस्ति इति। तत्र ये मंत्राः सन्ति ते एव मंत्राः अत्र समानरीत्या निरूपिताः सन्ति। तर्हि भगवत्पादानां यद् ज्ञानमस्ति तद् वैदिकं ज्ञानमस्ति इति अत्र कथनस्य तात्पर्यम्। उपनिषदः समावेशः भवति वैदिकवाङ्मये। एवं च विवेकचूडामणौ तु
अनुष्टुप् छन्दसि वा अन्येषु छन्दस्सु श्लोकाः निरूपिताः सन्ति, किन्तु तथापि द्वयोः साम्यं वर्तते। अतः भगवत्पादानां ज्ञानमपि वैदिकं ज्ञानं, वैदिकपरम्परया परिवेशनात्मकं ज्ञानं। भगवत्पादा परिवेशयन्ति, निरूपयन्ति, प्रतिपादयन्ति, तत् वेदेन सम्बद्धं वर्तते इति कृत्वा अध्यात्मोपनिषद् इत्यत्र ये मन्त्राः सन्ति ते एव मन्त्राः अत्र केनचिद् व्याजेन श्लोकस्वरूपेण प्रतिपादिताः सन्ति, समानरूपेण। किन्तु अपौरुषेयं वाक्यं वेदः तद्वत् पौरुषेयं वाक्यं पुराणं शास्त्रम् इति कथ्यते। वेदा अपौरुषेयाः, तर्हि यथा अस्माभिः ज्ञातम् आत्मा शुद्धः तर्हि शरीरम् अशुद्धं, तद्वत् अपौरुषेयं वाक्यं वेदः, तर्हि पौरुषेयं वाक्यं पुराणं शास्त्रं धर्मशास्त्रम् एवं च लौकिकसंस्कृतं तद्वैदिकं संस्कृतं। तर्हि अत्र आदौ अस्माभिः पदच्छेदः क्रियते। चिदात्मनि सदा नन्दे आनन्दे वा देहारूढम् अहं धियं निवेश्य लिंगम उत्सृज्य केवलः भव सर्वदा इति पदच्छेदः। सर्वदा इत्यस्य शब्दस्य द्वौ अर्थौ भवतः। एकः अर्थः भवति सदा सर्वदा अर्थात् अनवरतया, अनवरततया, नैरन्तर्येण, सातत्येन इति एकः अर्थः। द्वितीयः अर्थः भवति सर्वदा अर्थात् सर्वं ददाति इति सर्वदा। शारदा शारदां भोज वदना वदनाम्बुजे सर्वदा सर्वदा अस्माकं सन्निधिं सन्निधिं क्रियात्। तर्हि इत्यत्र एतस्मिन् श्लोके सर्वेपि शब्दाः तादृशाः यत्र द्वयोः शब्दयोः संगतिः वर्तते, समानौ शब्दौ प्रतीयते, किन्तु तत्र अर्थभिन्नता वर्तते। अतः तत्र श्लेष अलङ्कारः अपि अस्ति। एवं च एतस्य श्लोकस्य एकम् इदं वैशिष्ट्यमपि प्रदत्तं वर्तते, मल्लिनाथः कथयति। तर्हि उत्तमं तद् मङ्गलाचरणं तेषाम् आसीत्। अत्रापि तथैव वर्तते। किमुक्तं, किं कथयति? तर्हि देहारूढः अस्माकं स्वभावः देहारूढः। अस्माभिः कदाचित् अवलोक्यते चेत् कदाचित् शारीरिकदृष्ट्या एव अवलोक्यते। शारीरिकदृष्ट्या नाम स्थूलदृष्टिः, जडदृष्टिः। अस्माकं नेत्रयोः पुरस्ताद् यद् किमपि अस्ति तस्य यत् स्थूलस्वरूपम् अस्ति तदेव वयं पश्यामः। तत्र या सूक्ष्मदृष्टिः कर्तव्या वर्तते। स्थूलरूपेण यद् अवलोक्यते तस्य वस्तुनः सूक्ष्मं स्वरूपं किम् अस्ति तदपि द्रष्टव्यं भवति, किन्तु वयं तद् न पश्यामः। उदाहरणार्थं कथयामि। वयं यदि उद्यानं गच्छामः चेत् तत्र विविधानि पुष्पाणि विकसितानि सन्ति, तानि पुष्पाणि सुन्दराणि सन्ति इति वयं पश्यामः। किन्तु एतस्मिन् पुष्पे यः सुगन्धः अस्ति कया रीत्या कः तत्र आगत्य तत् पूरयति तस्मिन् विषये अस्माभिः विचारः न क्रियते। पुनश्च मरुद्वहति सौरभं, यदि वायुः प्रवहति चेत् तस्य पुष्पस्य यत् सौरभम् अस्ति तत् सौरभं वहति, नयति, विस्तारयति, स्थानात् स्थानं गमयति। तर्हि एवं प्रकारेण मनुष्यस्य कदाचित् संज्ञा भवति, भवतु शरीरे आत्मा भवति, तथापि कदाचित् अस्माभिः संबोधनं क्रियते अयं जडः अस्ति।
जडः अस्ति चेत् कया रीत्या वक्तुं शक्नोति, कया रीत्या श्रोतुं शक्नोति, कया रीत्या गन्तुं शक्नोति, कया रीत्या रसास्वादं कर्तुं शक्नोति, कया रीत्या चलितुं शक्नोति, कया रीत्या स्पर्ष्टुं शक्नोति। किन्तु जड इति संज्ञा किमर्थं दीयते? एकमेव कारणं वर्तते। तस्य नेत्रयोः पुरस्ताद् यत्किमपि अस्ति तत्र तस्य जडबुद्धिः अस्ति इति कृत्वा सः जडः अस्ति इति संज्ञा दीयते। यत् स्थूलमेव पश्यति, सूक्ष्मं किमपि न पश्यति, सूक्ष्मं न पश्यति, तर्हि कया रीत्या सूक्ष्मदृष्ट्या द्रष्टव्यमस्ति चेदुक्तं वर्तते। अस्माकं हस्ते एकं पात्रमस्ति, पात्रे दुग्धमस्ति, किन्तु तथापि अस्माभिः तस्मिन् दुग्धे घृतं द्रष्टव्यं। कारणं दुग्धस्य अन्तिमः परिणामः अस्ति घृतं। तद्वत् अस्माभिः तद् द्रष्टव्यमस्ति। इक्षौ गुडः, पुष्पे गन्धं, तिले तैलं। यदि तिलाः अस्माकं समक्षं विराजमानाः सन्ति चेत् तत्रापि अस्माभिः तैलं द्रष्टव्यम्। तद्वत् पश्यात्मानं विवेकतः यदि शरीरम् अस्माभिः अवलोक्यते चेत् तस्मिन् शरीरे स्थितस्य आत्मनः दर्शनमपि अस्माभिः कर्तव्यं भवति। सा विवेकपूर्णा दृष्टिः। यदि तादृशी दृष्टिः अस्ति चेत् जडता नास्ति वा जडसंज्ञा नास्ति वा जड इति संबोधनं नास्ति। पुष्पे गन्धं तिले तैलम् अस्ति तद्वत् पश्यात्मानं विवेकतः। तर्हि इयम् एका दृष्टिः अस्ति, विवेकपूर्णा दृष्टिः अस्ति। अत्रापि उक्तं यद् मनुष्यस्य यः स्वभावः अस्ति सः स्वभावः जडः वर्तते। तर्हि यः सूक्ष्मं द्रष्टुं न शक्नोति सः जडः। यदि कश्चित् संबोधनं करोति यदयं जडः वा संबोधनं न करोति जडः, तथापि सः जडः। कः जडः? यः सूक्ष्मं न पश्यति सः जडः। अस्माभिः विचार्यते यद् कोऽपि मां जड इति संबोधनं न करोति यदयं जडः इति। किन्तु यदि अहं सर्वत्र स्थूलदृष्ट्या एव पश्यामि चेत् मया एव मह्यं कथनीयं यद् अहं जडः। भगवत्पादाः कथयन्ति यत् त्वया देहारूढां यद् एकस्मिन् देहे या आरूढ़ा मतिः वर्तते सा मतिः नाम अहं बुद्धिः। अहं करोमि इति वृथा अभिमानः। अहं बुद्धिः, अहमिकया, अहं बुद्धिः, अहम् अस्मि, अहम् एवं प्रकारेण, अहम् एतादृशः, अहम् इत्थम्। तर्हि एतादृशः यः भावः वर्तते, एतादृशी या बुद्धिः वर्तते, अहं धियम् इति अहंतापूर्णा बुद्धिः, अहंकारः, अहंता बुद्धिः। तर्हि एतादृशी बुद्धिः जड़ शरीरे मास्तु। अत्र भगवत्पादे उक्तं निवेश्य अर्थात निवेशं कृत्वा, निवेश्य सूक्ष्म शरीरं, सूक्ष्मम् अत्र लिंगम् उत्सृज्य, अत्र लिंगं नाम सूक्ष्म शरीरम्। तर्हि सूक्ष्म शरीरात् निष्कास्य उत्सृज्य त्यक्त्वा परित्यज्य केवलः, अत्र केवलो भव सर्वदा इति उक्तं। तर्हि केवलः विशेषणमस्ति इति कृत्वा त्रिषु लिङ्गेषु चलति। केवलः, केवला, केवलं। परमात्मनि केवला बुद्धिः। एतस्य भक्तस्य बुद्धिः अस्ति किन्तु केवला परमात्मनि। ज्ञानमस्ति किन्तु केवलं वैदिकं ज्ञानं। तद्वत् केवलः अर्थात असंगः परमात्मनि एव त्वं सर्वदा भव। अत्र भव इति क्रियापदं वर्तते। परमात्मनि लीनो भव। स्थूल शरीरे तव या अहं बुद्धिः वर्तते तां बुद्धिम् उत्सृज्य निष्कास्य
लिंगशरीरमपि त्यक्त्वा सूक्ष्मातिसूक्ष्मं त्वया यद्द्रष्टव्यमस्ति तद्दृष्ट्वा त्वं सर्वदा केवलः भव, असंगो भव। अत्र केवलः भव नाम असंगो भव। तर्हि अस्माभिः एकान्ते स्थातव्यम् इति एकः अत्र भावः। कदाचित् बहूनां मध्ये अस्माकं स्थितिः अस्ति, तथापि अस्माभिः अन्तःकरणात् तु तथैव विचारणीयम्, अहमत्र एकाकी अस्मि। यदि एकाकी अस्मि चेत् अहम् एकान्ते अस्मि। एकलता अस्ति वा विकलता अस्ति, एतादृशः भावः कदाचित् समुत्पन्नः भवति चेत् भवति, किन्तु किं विचारणीयम्? एकान्ते सुखमास्यताम्, एकान्ते सुखमास्यताम्। शास्त्रेषु अयम् उपदेशः बहुधा प्रदत्तः, अयम् उपदेशः शास्त्रेषु बहुधा प्रदत्तः। भगवत्पादानामेव इदं वचनं वर्तते, एकान्ते सुखमास्यताम्। किन्तु बहुभिः गुरुभिः एतादृशः उपदेशः प्रदत्तः यद् एकान्ते स्थातव्यम्, एकान्ते स्थातव्यम् इति। किन्तु वास्तविकरूपेण एकान्ते स्थातव्यम् इति ज्ञानं यदि केनचित् प्रदत्तं चेत् कोरोना काले तेन रोगेण तद् ज्ञानं प्रदत्तम्। एकान्ते सुखमास्यताम्। कोऽपि केनापि सह स्थातुं न शक्नोति। एकस्मिन् गृहे एव सभ्याः सर्वेपि सन्ति, तथापि एकः तत्र एवं प्रकारेण। एवं च कश्चित् अस्माभिः ज्ञातः यदयं कोरोनाग्रस्तः अस्ति, तर्हि तस्य सम्पर्के न कोऽपि भवति, पश्चात् सः एकान्ते भवति। तर्हि शास्त्रेषु पूर्वमेव निगदितमासीत् यद् एकान्ते सुखमास्यताम्। तर्हि संगम उत्सृज्य असंगभावेन असंगशस्त्रेण दृढेन चित्वा, तर्हि असंगभावेन नाम न स्थानस्य मोहः, न वस्तुनः मोहः, न पदस्य मोहः। एवं प्रकारेण यः असंगे तिष्ठति, आत्मना सह तिष्ठति। अहं मया सह उपविष्टः अस्मि। अस्माभिः कुत्रचित् गम्यते, यत्र अस्माकं परिचिताः भवन्ति, पश्चात् अस्माकम् अवलोकनं कृत्वा ते पृच्छन्ति, भवता सह अन्य कः समागतः अस्ति, कश्चित् भवता सह कः आगतः? तर्हि प्रायः अस्माभिः सह केचन भवन्ति, यद् अयमपि मया सह वर्तते, अयमपि मया सह वर्तते, यदि मिलित्वा गम्यते चेत्। किन्तु कदाचित् वयम् एकाकिनः, अस्माभिः सह न कोऽपि वर्तते। तथापि यदि कश्चित् पृच्छति यद् भवता सह अन्यः कश्चित् समागतः, तर्हि यदि अस्माकं पार्श्वे एकान्तिकं सुखं वर्तते चेत् तस्मिन् समये वक्तुं शक्यते यद् मया सह अद्य अहम् आगतवान् अस्मि। बहुकालानन्तरं मया सह मम आगमनं जातमस्ति। बहुभिः सह अहं बहुवारम् आगतवान्, किन्तु अद्य अहं मया सह आगतवान् अस्मि। तर्हि अत्र उक्तं केवलो भव सर्वदा इति वाक्यं तदानीं चरितार्थं भवति। वयम् एकस्मिन् स्थाने उपविष्टाः, एवं च यदि दूरध्वनौ दूरवाण्यां वार्ता न चलति, एवमेव स्थिताः। यदि कश्चित् पृच्छति, एवमेव स्थिताः किं विचारयन्ति? तर्हि अस्माभिः वक्तव्यं भवति तस्मिन् समये यद् इदानीं मम वार्तालापः मया सह चलति। अहम् आत्मना सह संगोष्ठीं करोमि। बहुभिः सह बहुवारं वदामि, किन्तु अहं मया सह कदा वदामि? अत्र भगवत्पादाः तत् कथयन्ति। दिवसे एकवारम् अस्माभिः स्वेन सह वार्तालापः कर्तव्यः। अहं मया सह उपविष्टः अस्मि, अहं मया सह वार्तालापं करोमि, एवं च अहं मया सह आनन्दम् अनुभवामि। अन्यैः साकं तु अस्माभिः आनन्दस्य अनुभवः कदाचित् क्रियते, कश्चित् मिलति। समानशीलव्यसनेषु सख्यम् इति कश्चित् समानरूपेण कश्चित् मिलति चेत् अस्माभिः आनन्दः क्रियते, अस्माभिः आनन्दः अनुभूयते यत् भवता सह वार्तालापकरणेन बहु आनन्दः आगतः, ज्ञानचर्चा जाता इति।
किन्तु एतादृशः एव अनुभवः यदा अस्माभिः स्वेन सह कर्तव्यः भवति तर्हि अस्ति तादृशः अनुभवः। तस्मिन् अनुभवे तु शून्यत्वमस्ति। ओ एतादृशस्तु अस्माभिः कदापि विचारः अपि न कृतः, किम् एवं प्रकारेण कर्तुं शक्यते? शक्यते। शास्त्रेषु उक्तं वर्तते, भवता सह भवतां वार्तालापः भवतु, भवता सह भवताम् उपवेशनं भवतु, पश्चात् ज्ञातुं शक्यते यत् कीदृशः आनन्दः। तदानीं तस्मिन् अवसरे भगवत्पादैः लिखितं स्यात् एकान्ते सुखमास्यताम्, सुखपूर्वकम् आस्यताम् एकान्ते। महापुरुषाः तु तथापि वदन्ति कथयन्ति च यद् एकान्ते नाम एकस्यापि अन्तः अहम् अत्रापि नास्मि, कोऽपि नास्ति, तादृशी अवस्था, तादृशी स्थितिः भवति चेत् एकान्तम्। एकः एव उपविष्टः अस्ति, अन्यः कोऽपि नास्ति प्रकोष्ठे चेत् अस्माभिः विचार्यते यद् इदानीम् एकान्ते अस्मि, अहम् एकः एव अस्मि इति। अहमपि अत्र नास्मि। एतादृशं यदा वैचारिकं जगत् भवति तदानीम् एकान्त, एकस्यापि अन्तः इति एकान्तम्। एकान्ते सुखमास्यताम्। शून्यत्वं, शून्यवादः, शून्यत्वं। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। एतादृशी स्थितिः। अन्यथा अस्माभिः विचार्यते न इदानीम् अत्र तु अहम् एकाकी एव अस्मि, एकस्यापि अभावः इति एकान्तम्। एतादृशी स्थितिः अत्र प्रदत्ता वर्तते। तर्हि अस्माकं बुद्धिः देहारूढा बुद्धिः वर्तते, तत्र स्थूलं सर्वं पश्यति इति कृत्वा सः जडः अस्ति, इति कृत्वा मनुष्ये जडत्वम् आगच्छति। अन्ये ये जीवाः सन्ति, ये पशवः सन्ति, ये खगाः सन्ति, तेषु इयं विवेकबुद्धिः नास्ति यद् आत्मा शुद्धः अस्ति, नित्यः अस्ति, असङ्गः अस्ति, एतादृशानि विशेषणानि आत्मनः सन्ति इति अन्ये जीवाः न जानन्ति। इति कृत्वा ते जडाः सन्ति इति वक्तुं शक्यते। किन्तु अस्माभिस्तु तथा विचारयितुं शक्यते, किन्तु तथापि वयं न विचारयामः, तदपि सत्यमस्ति। यदि न विचारयामः चेत् जडत्वम् अस्मासु विराजते इति ज्ञेयम्। अत्र उक्तं चिदात्मनि सदानन्दे। तर्हि देहारूढे अहं बुद्धि या वर्तते सा बुद्धि कुत्र योजनीया? सदानन्दे। यः ईश्वरः, यः विभुः, यः परमात्मा, यद् ब्रह्मतत्त्वं सदा सर्वदा आनन्दावस्थायां विराजते, तत्र योजनीया इयं बुद्धिः। सदानन्दे चिदात्मनि सदानन्दे देहारूढाम् अहं धियम् अहंता पूर्णा या बुद्धिः वर्तते सा बुद्धिः कुत्र योजनीया? अर्थात् स्थान परिवर्तनं कर्तव्यमस्ति। केवलं यदि अस्माकं मनसि मलिनाः विचाराः आगच्छन्ति चेत् किं कर्तव्यं? तर्हि शास्त्रेषु उक्तमस्ति प्रथमवारं तु स्थानं परिवर्तनं कृत्वा कुत्रचित् गन्तव्यं, तत् स्थानं त्याज्यं, त्यक्त्वा गन्तव्यम्। अतः अत्र भगवत्पादाः पुनः कथयन्ति यत् देहे तव या बुद्धिः अस्ति सा बुद्धिः ततः संगृह्य सदानन्दे योजनीया भवति। एतदेव कर्तव्यं। तत्कार्यं केन कृतं? तर्हि तत्कार्यम् एकेन महापुरुषेण कृतं। न कृतं, कृत्वा कथितं। न केवलं कथितं, अनुभूय कथितम्। सः महापुरुषः कः अस्ति? इति मतिरुपकल्पिता वितृष्णा भगवति सात्वतपुङ्गवे विभुम्नि स्वसुखमुपगते क्वचिद्विहर्तुं प्रकृतिमुपेयुहि यद्भवप्रवाहः। पितामहः भीष्मः स्वयं स्वमुखात् उक्तवान् यत् मम इयं या मतिः वर्तते, या बुद्धिः वर्तते सा देहारूढा नास्ति, संसारविमुखा वर्तते। तां विमलां मतिं शुद्धां बुद्धिं अहं त्वयि योजयामि, उपेयुषि।
अहं तत्र त्वयि योजयामि, त्वयि स्थापयामि, तेन मम त्वयि रतिरस्तु, मतिरस्तु, प्रीतिरस्तु, एतादृशः भावः तेन महापुरुषेण तत्र निरूपितः वर्तते। यदि अवसरः मिलति चेदेकवारं भीष्मस्तुत्याः पाठः कर्तव्यः, भीष्मस्तुतेः पाठः कर्तव्यः। तदानीं ज्ञातुं शक्यते यद् अहं बुद्धिः, अहं धियं सदानन्दे कया रीत्या योजयितुं शक्यते, केन योजिता, केन स्थापिता। मम मतिरास्तां, मम मतिः त्वयि भवतु। भगवान् कथयति यद् अहम् इच्छामि, अहं याचनां करोमि, मह्यं ददातु तव मनः तव बुद्धिं च, किन्तु अस्माभिः न दीयते। भगवान् कथयति मन्मना भव मद्युक्तो मद्याजी मां नमस्कुरु, मयि एव मन आदत्स्व मयि बुद्धिं निवेशय। परमात्मा कथयति निवेशय निवेशय, किन्तु वयं न निवेशयामः। किमर्थम्? अहं बुद्धिः, किमर्थं? जडत्वं, किमर्थं? देहारूढ़ा बुद्धिः इति कृत्वा। किन्तु यदा कालः आगच्छति, यथा भीष्मः अपि उक्तवान्, यदा उत्तरायणस्य कालः आगतः, किन्तु आजीवनं तेन सा निर्मला बुद्धिः निर्मलतया सुरक्षिता आसीत्। अतः अन्तिम समये सा ददाति, कथयति च अयदहं समर्पयामि, त्वयि स्थापयामि, तुभ्यं ददामि, दत्तं मया निजमनस्तदिदं गृहाण, रत्नाकरोऽस्ति सदनं गृहिणी च पद्मा, किं देयमस्ति भवते जगदीश्वराय। राजा गृहीत मनसे मनसे च तुभ्यं, दत्तं मया निजमनस्तदिदं गृहाण। सीता गृहीत मनसे च तुभ्यं, दत्तं मया निजमनस्तदिदं गृहाण। रामानुज संप्रदाये एवं प्रकारेण एतस्य पद्यस्य गानं भवति। सीता गृहीत मनसे मनसे च तुभ्यं, यदा भगवान् श्रीरामः जनकपुर्यां पुष्पाणि नेतुं गच्छति, वनम् उपवनम् उद्यानं, तत्र प्रथमवारं यदा सीतादर्शनं भवति, तस्मिन् समये रामस्य या स्थितिः वर्तते, तां स्थितिं विलोक्य अयं श्लोकः तत्र आगतः इति ते कथयन्ति। सीता गृहीत मनसे मनसे च तुभ्यं, दत्तं मया निजमनस्तदिदं गृहाण। तर्हि एवं प्रकारेण अस्माभिः समर्पणरीत्या मनः परमात्मने प्रदेयं वर्तते, बुद्धिः परमात्मने प्रदेया अस्ति। अस्माकं पार्श्वे बुद्धिः अपि तादृशी नास्ति या दातुं शक्यते, तादृशी नास्ति। बुद्धिस्तु अस्ति, किन्तु दातुं योग्या नास्ति। परमात्मा कथयति अहं जानामि कीदृशो अस्ति इति कृत्वा तु अहं कथयामि ददातु। तव मनः कीदृशमस्ति तदपि अहं जानामि, मलिनमस्ति, ददातु, तथापि अहं कथयामि ददातु, अस्माभिः तथापि न दीयते। अन्यथा अत्र तु उक्तं यद् मलभाण्डवत् एतत् सर्वं त्याज्यमस्ति। तर्हि अस्माकं मनसि अपि मलत्वमस्ति, बुद्धौ अपि मलत्वमस्ति, तथापि न त्यज्यते। भगवान् कथयति ददातु ददातु, तेन त्वं निर्मलो भविष्यसि। तर्हि अत्र चिदात्मनि सदानन्दे देहारूढामहं धियं निवेश्य लिंगमुत्सृज्य, सूक्ष्म शरीरात् अपि उत्सृज्य, अर्थात बुद्धि तत्रापि मास्तु, स्थूल शरीरे तु मास्तु एव, सूक्ष्म शरीरे अपि मास्तु। केवलो भव सर्वदा, असंगो भव सर्वदा, परमात्मनि लीनो भव सर्वदा, ध्यानमग्नो भव सर्वदा। एवं प्रकारेण परमात्मना उपदेशः प्रदत्तः वर्तते। मार्गदर्शिका तु अस्ति, मार्गः अपि अस्ति, चलितुम् इच्छा नास्ति। शास्त्राणि तु कथयन्ति
यदनेन मार्गेण गन्तुं शक्यते। बहवः ऋषयः गताः, मुनयः गताः, भवतु कुत्रचित् कुत्रचित् मतान्तरं वर्तते। श्रुतिर्विभिन्ना स्मृतयोऽपि भिन्ना इति अस्माभिः भिन्नभिन्नभावः दृश्यते। मार्गेषु अपि अस्माकं तथैव बुद्धिः तादृशीरेव बुद्धिः वर्तते। यद् अयं मार्गः राजदुर्गं प्रति गच्छति, अयं मार्गः सुदामापुरीं प्रति गच्छति, अयं मार्गः द्वारिकां प्रति गच्छति, किन्तु सर्वेषु वाक्येषु एकः शब्दः समानः वर्तते, यद् मार्गः कुत्रचित् गच्छति। तर्हि अध्यात्मपरम्परायाम् अस्माकं भारतदेशे ये केचन महापुरुषाः समभवन्, तैः सर्वैः महापुरुषैः यः कोऽपि ग्रन्थः प्रदत्तः, सः ग्रन्थः एकः मार्गः वर्तते, किन्तु अस्माभिः स्थूलदृष्ट्या येषां मार्गाणाम् उल्लेखः क्रियते ते सर्वेपि मार्गाः भिन्नेषु भिन्नेषु स्थानेषु गच्छन्ति वा भिन्नं भिन्नं स्थानं प्रति गच्छन्ति। किन्तु शास्त्ररूपाः मार्गाः ये सन्ति ते भवतु भिन्नाः मार्गाः सन्ति। अष्टावक्रगीतायाः एकः मार्गः, भगवद्गीतायाः एकः मार्गः, रामचरितमानसस्य एकः मार्गः, भागवतमहापुराणस्य एकः मार्गः, किन्तु ते सर्वेपि मार्गाः एकमेव स्थानं प्रापयन्ति। आकाशात् पतितं तोयं यथा गच्छति सागरं, सर्वदेव नमस्कारं केशवं, नमस्कारः केशवं प्रति गच्छति। तर्हि एवं प्रकारेण अयमपि विवेकचूडामणिरिति एकः प्रशस्तमार्गः, यः मार्गः अपि परमतत्त्वं प्रति नयति इत्येव भावः। अस्तु, कालः सञ्जातः इति कृत्वा अयं जनः अत्रैव विरमति। द्वाभ्यां श्लोकाभ्यां सत्रमिदम् अस्माभिः भगवच्चरणयोः समर्प्यते। भीष्मस्तुतिः अस्माभिः पठनीया, एवं च अध्यात्मोपनिषद् यदि अस्ति चेत् तस्यापि एकवारम् अवलोकनं दर्शनं कर्तव्यं। धर्मस्य विजयो भूयाद् अधर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलं। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। ॐ